ॐ बृहस्पतिस्तोत्रम्। ॐ अस्य श्री बृहस्पतिस्तोत्रमन्त्रस्य घृत्समदऋषिः अनुष्टुप् छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं जपे विनियोगः। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः। वागीशोऽधिषणो दीर्घश्मश्रु पीताम्बरो युवा। सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः। दयाकरः सौम्यमूर्तिः सुरार्चः क्रीडमलद्युतिः। लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः। तारापतिश्चाङ्गिरसो वेदवैद्यापितामहः। भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत्। आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। जीवेद् वर्षशतं मर्त्या पापं नश्यति नश्यति। यः पूजयेद् गुरुदिने पीतगन्धाक्षताम्बरैः। पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं। ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेद् गुरोः। ॐ श्रीविष्णुद्वादशनाम पञ्जरस्तोत्रम्। पुरस्तात् केशवः पातो चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलवृद्विष्णु पद्मकिञ्जल्कसन्निभः। आग्नेय्यामरविन्दाभो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणि निर्ऋत्यां ज्वलनप्रभः। वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यं पुण्डरीकावः श्रीधर पट्टसायुधः। विद्युत्प्रभो ऋषिकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः। सर्वायुधः सर्वशक्ति सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्कासः पाशहस्तोपराजितः। सबाह्याभ्यन्तरं देहं वाप्य दामोदरस्थितः। एवं सर्वत्र मच्छिद्रं नाम द्वादशपञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन। गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः। वागीशोऽधिषणो दीर्घश्मश्रु पीताम्बरो युवा। सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः। दयाकरः सौम्यमूर्तिः सुरार्चः क्रीडमलद्युतिः। लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः। तारापतिश्चाङ्गिरसो वेदवैद्यापितामहः। भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत्। आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः। जीवेद् वर्षशतं मर्त्या पापं नश्यति नश्यति। यः पूजयेद् गुरुदिने पीतगन्धाक्षताम्बरैः। पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं। ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेद् गुरोः। पुरस्तात् केशवः पातो चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलवृद्विष्णु पद्मकिञ्जल्कसन्निभः। आग्नेय्यामरविन्दाभो मुसली मधुसूदनः।
त्रिविक्रमः खड्गपाणि निर्ऋत्यां ज्वलनप्रभः वायव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यं पुण्डरीकावः श्रीधर पट्टसायुधः विद्युत्प्रभो ऋषिकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधः सर्वशक्ति सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्कासः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं वाप्य दामोदरस्थितः एवं सर्वत्र मच्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयं नास्ति कदाचन गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोऽधिषणो दीर्घश्मश्रु पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्चः क्रीडमलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवैद्यापितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेद् वर्षशतं मर्त्या पापं नश्यति यः पूजयेद् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडा शान्तिर्भवेद् गुरोः।